श्रीगुरुभ्यो नमः श्रीमान् वेङ्कटनाथार्यकवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि श्रीमहावीरवैभवमिति श्रीमद् रामायणस्य संक्षेपरूपस्य श्रीवेदान्ताचार्याणां श्रीवेदान्तदेशिकवर्याणां कृतेः व्याख्यामनुसृत्य क्रियमाणचर्चायां एतावत्पर्यन्तं युद्धकाण्डे रावणसंहारोत्तरं सीतापरिग्रहपर्यन्तं दृष्टमस्माभिः ग्रन्थस्थपङ्क्तिः पूर्वभागे या अस्माकं चर्चाविषयः आसीत् सा पङ्क्तिस्तु स्वसमयविघटितः एतदग्रे

तत्रादौ विभीषणपशंवदीकृतलङ्कैश्वर्या अहं हत्वादशग्रीवं सप्रहस्तं सबान्धवं राजानं त्वां करिष्यामि सत्यमेतत् ब्रवीमिते इति रामेण प्रतिज्ञा रामो द्विर्नाभिभाषते इति वाक्यं सत्यं कुर्वन् युद्धोत्तरं विभीषणं लङ्काधिपतिं करोति रघुरामः श्रीमहावीरवैभवस्थापङ्क्तिः विभीषणवशंवदीकृतलङ्कैश्वर्या इति तत्र पदविभागः विभीषणवशंवदीकृतलङ्कैश्वर्या विभीषणरावणभ्रातुः वशंवदीकृत स्वाधीनं राज्यं विभीषणस्य कारितः तादृश लङ्कैश्वर्या लङ्का इति ऐश्वर्यं यस्य सः यथा प्रतिज्ञातं तथैव लङ्का नाम ऐश्वर्यं विभीषणाय प्रदत्तवान् सोऽयम् इत्यर्थः ततः अग्रिमा अग्रिमापङ्क्तिः निष्पन्नकृत्य रामस्य अवतारप्रयोजनं दुष्टस्य रावणस्य वधः तत्सम्पन्नम् अतः निष्पन्नकृत्य निष्पन्नं कृत्यं यस्य तादृशः इत्यर्थः निष्पन्नं नाम परिपूर्णं सम्पन्नं कृत्यं कार्यम् इति रामः ಸಂಪನ್ನಸವಾರ್ಯ ಸಂಬೋಧಿ ಇತಪ್ಯಗ್ರೆ ಖಪುಷ್ತರಿಪುಪಕ್ಷ ಪಂಕ್ತಿ ರಾಜತಂತ್ರೇ ಉಚ್ಯತೆ ಶತ್ರು ಶಂತ್ಯಜ್ಯ ಶತ್ರು ಸಮೂಲಪರಿ ಸಬಂಧುಗಣ ನಾಶೇದಿತಿ ರಾಜತಂತ್ರ ಕಥಯತಿ ರಾವಣಸ ಸಹೋದರ ಯುದ್ಧ ನ ಮಾರಿಭೀಷಣ పూర్వం యథా ఉంటుంది సంపాదిత్యం యుజ్యతే శత్రుశేషం అవశిష్టమే ఖలు ఇతోపీ అగ్రి పంక్తి కథయతి కపుష్తరిపు పక్షాయ వస్తున సర్వ తాదృశ్ గగనకూసుమం వ్యవహార లోకే దృశ్యతే గగనే కుసుమం కదా నవితు అర్హతి సర్వ జ్ఞాయతరే आकाशे पुष्पस्य आविर्भावः उपस्थितिः न शक्यते इति एवमत्र ख अर्थात् आकाशः पुष्पितः कुसुमीकृतः रिपुपक्षः शत्रुपक्षः शत्रुगणः शत्रु सर्वविधशत्रूणां संहारं कृत्वा तान् गगनकुसुमानि कृतवान् यः तस्य सम्बुद्धिः अर्थात् स्थि शत्रुशेषः न अवशिष्यते तथा कृतवानिति, विभीषणस्तु न शत्रुः शत्रुगणे सः अन्तर्न भवति इति विभीषणशरणागत्या सः सर्वदा शत्रुपक्षे न गण्यते इतः अग्रिमा पङ्क्तिः पुष्पकरभसगतिगोष्पतीकृतगगनार्नव युद्धं सम्पन्नं रघुरामः विजयी

पदशः अर्थं पश्यामश्चेत् पुष्पकः तन्नाम विमानक विमानस्य रभसः वेगः रभसहर्षवेगयोः इत्यवरः गोष्पदीकृतगोः पादपरिमितं स्थानम् अत्यल्पं स्थानमिति तथा कृतः गगनार्णव आकाश इति विशालः समुद्रः इति आकाश इति विक् विशालसमुद्रोपि गोष्पदीकृतः

पदखुरपरिमितमिव कारितं येन सः तादृशजनस्य सम्बुद्धिः इति इतोप्यग्रे महावीरवैभवे अग्रिमः घटः वनवासकालः अतीतः रामरावणयोः युद्धं सम्पन्नं ससैन्यं सीतालक्ष्मणविभीषणादिभिः अयोध्यां प्रति प्रस्थितवान् पुष्पकविमानेन रामः एतदुत्तरं नन्दिग्रामे भरतसमागमः ततोत्तरं रामपट्टाभिषेकः इति अस्य घट्टस्य विवरणम् एवं दीयते प्रतिज्ञार्णवतरण भरत मनोरथसंहित सिंहासनाधिरूढ प्रतिज्ञा अर्णव तरण भरत मनोरथ संहित सिंहासन अधिरूढ प्रतिज्ञार्णवाः चतुर्दशवर्षाणि यावत्

सिंहासनाधिरूढ सिंहासनम् अधिरूढम् अथवा सिंहासनं नाम अधिकारं पदवीम् अधिरूढवान् यः सः तस्य सम्बुद्धिः तात्पर्यं तावत् चतुर्दशवर्षाणां मनवासः इति प्रतिज्ञार्णवं तीर्त्वा उत्तरक्षणे एव भरतेन प्रीत्या सन्तोषेण पुनरर्पितसिंहासने अधिरूढवान् सः तादृशः हे पट्टाभिषिक्तः रामः इति भावः इतोप्यग्रे उत्तररामचरितस्य कथा प्रचलिष्यते तदग्रे पश्यामः वयं निगमान्तमहादेशिकाय नमः